ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र त्रयस्त्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयस्त्रिंशे पाठे तत्र अष्टन आविभक्तौ अष्टाभ्य औष् इति सूत्रद्वयान्तर्गतत्वेन ये विशिष्टाः विचाराः कृताः ते विचाराः अस्माभिः तत्र पठिताः। तत्र गतपाठे या चर्चा आरब्धा आसीत् यत् जश्शसोः अनुमीयमानम् आत्वं प्राधान्ये एव न तु गौणतायाम् इति इत्यत्र तत्र भाष्यप्रामाण्यमपि व्याख्यात्रा यद् अस्माकं कृते सूचितं तद् सन्दर्भे अस्माभिः तत्र अग्रे सर्वोऽपि विचारः अत्रत्यः पठितः। तत्र उक्तं तेन प्रियाष्टनो हलादौ एव वैकल्पिकमात्वं नाम वैकल्पिकम् आत्वं नाम विकल्पेन आत्वं भवति। अजादौ विभक्तौ तु इदम् आत्वं न भवत्येव इति। इदम् आत्वं भवत्येव इति यतोहि आत्वपक्षे इदानीम् एषा चर्चा तत्र आरब्धा वर्तते। एतावता आत्वाभावपक्षे अस्माभिः चर्चा कृता। ततः प्रियाष्टाः प्रियाष्टाभ्यां प्रियाष्टाभिः प्रियाष्टाभ्यः प्रियाष्टाभ्यः प्रियाष्टासु इत्यादीनि सर्वाणि अपि रूपाणि तत्र साधितानि विकल्पपूर्वकं सर्वाणि अपि रूपाणि अत्र क्रमशः व्याख्यात्रा अपि सरलक्रमेण अस्माकं कृते तत्र व्याख्यायां बोधितानि। ततः तत्र सरलतया व्याख्यायामपि उक्तं प्रियाष्टनो राजवत् सर्वं हाहावच्चापरं हलि इति तत्र अस्माकं सौकर्यार्थं सर्वोऽपि सिद्धान्तः सर्वान्ते उक्तः मूले ग्रन्थकारेण। ततश्च तत्र प्रियाष्टन् शब्दविचारेण नकारान्तानां शब्दानामपि विमर्शः तत्र सम्पन्नः अभूत्। ततः अग्रे अस्माभिः धकारान्ताः शब्दाः पठिताः। धकारान्तेषु अपि तत्र बुध इति शब्दः स्वीकृतः। बुध इति शब्दे तत्र भष्भावः भवति। एकाचो बशो भश्छन्तस्य स्थोः इत्यनेन जष्त्वं भवति चर्त्वं भवति। अतः तत्र हलादिविभक्तिः यदा परतः भवति तदा भुत् बुध् इत्यादीनि रूपाणि लभ्यन्ते। अन्यानि चापि बुधौ बुधः बुधः बुद्भ्यां बुत्सु इत्यादीनि अपि रूपाणि तत्र सम्भवन्ति इति अस्माभिः तत्र मूले एव पठितम्। किञ्च नकारान्तेषु प्रियाष्टन इति शब्दः यः अस्माभिः स्वीकृतः सः प्रयोगः वस्तुतः यद्यपि साधयितुं शक्यते परन्तु तस्य प्रयोगस्य अनभिधानमेव भवति। अतः अनभिधानत्वात् तादृशस्य प्रयोगस्य यत्नाय तत्र न प्रवर्तितव्यम् इति तत्र उक्तं। नाम शब्देन्दुशेखरग्रन्थे तथा उक्तं भवति। स च विषयः अस्माभिः तत्र पठितः। तदनन्तरं जकारान्तानां शब्दानां विषये अस्माभिः पठनं तत्र आरब्धं। तत्र जकारान्तेषु अपि सर्वादौ युज् इति शब्दम् आदाय अस्माभिः जकारान्तानां सिद्धिः कर्तव्या वर्तते। तदर्थं तत्र युज् इति धातुः यः वर्तते सः धातुः प्रातिपदिकत्वेन कथम् अस्माकं सविधे लब्धः भवेत् तस्मिन् विषये तत्र सूत्रम् अग्रे आरब्धम् आसीत्। कृतप्रकरणस्य कृदन्तप्रकरणस्य एव तत् सूत्रम् अस्माभिः दृष्टं। तत्र सूत्रमित्थं पठितं ऋत्विगदद्रिगस्रगदिगुष्णिगञ्च युजुकृञ्चाञ्च इति।
तत्र उक्तं यत् एभ्यः नाम ऋत्विगादयः ये अत्र पठिताः वर्तन्ते तेभ्यः तत्र क्विन् स्यात् नाम क्विन् इति प्रत्ययः भवति इति। अत्र नाम येषु अत्र ये परिगणिताः सन्ति तेषु एव युज् इति अपि भवति इति अस्माभिः तत्र दृष्टमेव। ततः तत्र वस्तुतः अत्र के वर्तन्ते इति विग्रहपूर्वकं नाम एभ्यः इत्यनेन केभ्यः सूत्रे ये परिगणिताः वर्तन्ते तेषां सूक्ष्मतया व्याख्यात्रा अस्माकं कृते परिचयः प्रदत्तः। किञ्च गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः अपि एतत् सूत्रे पठिताः ये शब्दाः तेषां शब्दानां परिचयसम्बद्धाः एव ताः पङ्क्तयः अस्माभिः पठिताः। अतः तासां पङ्क्तीनां विषये इतोपि वयम् इदानीम् अग्रे पठामः। नाम ताः पङ्क्तीः एकवारं पठित्वा अग्रिमे पाठे वयं प्रवेक्ष्यामः। तत्र उक्तं धातोः इत्यधिकृतं स्पृशोनुदुके क्विन् इत्यतः क्विन् इत्यनुवर्तते पञ्चम्यर्थे षष्ठी तदाह एभ्य इति ऋतौ उपपदे यज् धातोः धृष धातोः सृज् धातोः दिश धातोः ष्णिः धातोः अञ्चु धातोः युज् धातोः कृञ्च धातोश्च इत्यर्थः इति तत्र अस्माभिः पठितं। तदनन्तरं तत्र उक्तं यत् ननु ऋत्विकदध्रिक् इत्यादौ कुत्व द्वित्वादि कुतः इत्यत आह। नाम ऋत्विक् इत्यत्र ऋत्विज् इति वर्तते। तत्र कुत्वं नाम सूत्रे मूले कुत्वं कुतः श्रूयते। अपि च दध्रिक् इत्यत्र वस्तुतः धातुः कः धृष इत्येव वर्तते, ऋदुपदः धातुः सः। तथापि तस्य धातोः द्वित्वादिकार्यं विधाय दध्रिक् इति कुतः श्रूयते। तत्र किमपि विधानम् अस्ति वा, कानिचन सूत्राणि वर्तन्ते वा यत् तथा धृषधातुः दध्रिक् इति रूपेण श्रूयते। अपि च ऋत्विज् उपपदपूर्वक तत्र यज् इति धातुः यः वर्तते तत्र सम्प्रसारणादिकं दृश्यमानं वर्तते, कुत्वञ्च दृश्यमानं वर्तते। तत् कथं तद्विषये इदानीम् अग्रे चर्चा कर्तव्या अस्माभिः वर्तते। मूले एतद्जिज्ञासा सम्बद्धा या पङ्क्तिः तत्र उक्ता वर्तते तस्याः पङ्क्तेः समन्वयनम् अधुना अस्माभिः वर्तते कर्तव्यं। समीचीनम्। एतावान् विषयः तत्र अस्माभिः गतपाठे पठितः। समीचीनम्। अयञ्च अस्माकं क्रमे तत्र त्रयस्त्रिंशः पाठः प्रवृत्तः। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे चतुस्त्रिंशः पाठः अग्रे भवति तत्र आरब्धः। तत्र उक्तम् अलाक्षणिकमपीति मूले पश्यन्तु। अलाक्षणिकम् अपि किञ्चित् कार्यं निपातनात् लभ्यते इति उक्तमस्ति। वस्तुतः लाक्षणिकम् इत्यस्य शब्दस्य अर्थः कः भवति अथवा लक्षणम् इति किमुच्यते अस्माकम् अत्र व्याकरणशास्त्रे इति लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इत्यत्र वयं किञ्चित् श्रुतवन्तः स्मः। अत्र इतोपि तस्य आवृत्तिः भविष्यति। परिभाषायाः आवृत्तिस्तु न, परन्तु लक्षणशब्दस्य आवृत्तिः नाम तस्य अर्थावृत्तिः कथयति। लक्षणानि सूत्राणि तद्विहितं कार्यं लाक्षणिकम् एवं खलु। सूत्रैः यत् कार्यं विधीयते तत् कार्यं लाक्षणिकम् इति भवति। तर्हि मूले यदुक्तम् अलाक्षणिकमपि किञ्चित् कार्यं निपातनात् लभ्यते। नाम पश्यन्तु कथयति अग्रे व्याख्याता सूत्रतः प्रत्यक्ष
अनुपदिष्टम् अपि कार्यं नाम सूत्रमाध्यमेन प्रत्यक्षतया कार्यं क्वापि यदि नापि उक्तं कार्यं निपातनात् नाम सिद्धरूपनिर्देशात्। निपातनं नाम सिद्धरूपनिर्देशः। कस्यचित् शब्दस्य निपातनम् अथवा व्युत्पादनम् अकृत्वा सिद्धः यः शब्दः तस्य तथैव निर्देशः सिद्धरूपनिर्देशात् लभ्यते इत्यर्थः। कथयति तत्र ऋतौ उपपदे नाम किं किम् अत्र निपातितं वर्तते शब्देषु इति उच्यमानं वर्तते। अधुना अस्याः पङ्क्तेः स्पष्टता जाता। नाम अलाक्षणिकमपि यत्किञ्चित् कार्यं निपातनात् लभ्यते। नाम सूत्रमाध्यमेन यत् कार्यं न सिद्ध्यति तद् निपातनवशादपि तत् कार्यम् अस्माभिः साधयितुं शक्यते इति तत्र यदुक्तं। तर्हि प्रकृते ये शब्दाः पठिताः वर्तन्ते तेषु शब्देषु किं किं निपातितं वर्तते, कस्य कस्य सिद्धरूपस्य निर्देशः कृतः वर्तते, तदिदानीम् एकैकशः अस्मान् बोधयन् अस्ति तत्र ग्रन्थकारः। आदौ व्याख्याता तत्र कथयन् अस्ति। सः तु ग्रन्थकारः तु मूले साक्षात् यः शब्दः जकारान्तः स्वीकृतः वर्तते तत्रैव विमर्शं कुर्वन् अस्ति निरुपपदादियुजेः क्विन् इति। परन्तु व्याख्याता अस्मत्सौकर्यार्थं अग्रे च रूपाणां सिद्ध्यर्थम् अग्रे गत्वा पौर्वापर्यसम्बन्धे उपस्थिते विषयः स्पष्टतां गमिष्यति इत्येतदर्थं च अस्माकं कृते सर्वत्र किं किं निपातितम् अत्र वर्तते इत्येतं विषयं कथयन् अस्ति। समीचीनं कथयति तत्र ऋतावुपपदे यजेः क्विन् अर्थात् ऋतु इति उपपदं भवति, ततः यज् इति धातुः भवति, ततः क्विन् इति प्रत्ययः भवति। ऋतु यज् क्विन् कथयति तस्य कित्वात् नाम क्विन् कित् भवति। वचिसोऽपि यजादीनां किति इति सम्प्रसारणम्। एवं खलु यज् इत्यत्र यकारः इत्यस्य इकारः सम्प्रसारणवर्णः भवति। ततः अग्रे यः अकारः भवति सः नाम सम्प्रसारणात् लब्धः यः इकारः परतः च विद्यमानः यः अकारः इत्यनयोः सम्प्रसारणात् च इत्यनेन पूर्वरूपं भवति। एवं खलु तर्हि ऋतु इज् इति लभ्यते। ततः व्रश्च इति षत्वापवादः कुत्वञ्च नाम व्रश्च इत्यनेन षत्वं प्राप्यमाणम् आसीत् अस्य यज् धातोः जकारस्य, परन्तु तस्य अपवादः यद्भवति कुत्वं, तद् कुत्वम् अत्र निपातनेन लभ्यते। अन्यथा ष इति आदेशः तस्य भवति स्म व्रश्च इत्यनेन, परन्तु निपातनवशात् कुत्वम् अत्र भवति। अतः कुत्वे सति ऋत्विक् इति आगच्छति। नैव गकारः च छ ज क ख ग आम् तत्र कवर्गतृतीयः अत्र आगच्छति। अतः ऋत्विग् इति तत्र श्रूयते सूत्रे। अतः पश्यन्तु अत्र कानिचन कार्याणि तु सूत्रैः क्रियन्ते, परन्तु कुत्वादीनि कानिचन कार्याणि सूत्रैः अत्र भवितुं नार्हन्ति। तत् कार्यम् अत्र निपातनवशात् साध्यते इति भावः। समीचीनं। ततः तत्र अग्रे उच्यते धृषेः क्विनि। इदानीं धृषधातोः विषये उच्यते तत्र किं निपातितं कथयति धृषेः क्विनि। धृषधातुः इति उक्तः खलु दधृक् इत्यत्र। तर्हि का स्थितिः जायते धृष् क्विन् द्वित्वं धृष् क्विन् अन्तो दात्तत्वञ्च धृष् क्विन्। तर्हि तथापि दधृष् इति कथमागतम् इति चेत् तत्र धातोः द्वित्वं कृतं खलु धृष् हलादिशेष धृष् पुनः अभ्यासस्य अत्वम् उरदत्वं
धर् धृष्, ततः हलादिशेषः पुनः ध धृष् अभ्यासस्य तत्र अभ्यासचर्चा इत्यनेन जष्त्वं दधृष् दधृष् षकारस्य अत्र तदेव प्रकृतेपि कुत्वम् इति चिन्तयामि। षकारस्य प्रकृते दधृक् इति नाम तदेव निपातनवशादेव ककाररूपेण श्रवणं जायमानं स्यात् इति भाति वा न वा? अन्यथा कथं वा दधृष नाम धातुः तु वर्तते षकारः, तथापि तत्र ककारस्य श्रवणं कथं स्यात्? अन्यथा दधृड् दधृट् इति यदि जष्त्वं स्यात् षकारस्य स्थाने, तर्हि तु दधृड् दधृट् इति रूपद्वयं वा तत्र स्यात्। अतः अत्रापि यत् दधृक् इति ककारः श्रूयमाणः वर्तते, सः अपि तत्र निपातनवशादेव अवगन्तव्यः। अस्तु, विशेषस्तु यदि अग्रे अयं शब्दः अस्माकं पठनसमये आगमिष्यति तदा एव द्रक्ष्यामः। अस्तु, अग्रे कः धातुः उक्तः? सृज्। परन्तु मूले किं श्रूयते? सृग्। तत्र कथयति सृजेः कर्मणि क्विन् नाम सृज यः धातुः वर्तते, तस्मात् सृजेः नाम सृज् इति धातोः कर्मार्थे क्विन् प्रत्ययः विधीयते। सम्यक्। अग्रे उक्तम्, अग्रे तत्र उच्यमानम् अस्ति अमागमश्च नाम अमागमः अपि तत्र भवति इति भावः। एवं खलु? अतः तत्र सृज् अम् अस्ति मित्, अतः सः सृज् इत्यत्र यः ऋवर्णः वर्तते तस्मात् परतः आगत्य तिष्ठति। सृ अज यणसन्धिः भवति, ऋ स्थाने रेफः आगच्छति, सृ अज सृज इति सिद्ध्यति। इदमपि निपातनवशात् लभ्यते, एतदर्थं सूत्रं नास्ति। अमागमाय अत्र किमपि सूत्रं नास्ति। अग्रे किं वर्तते मूले? दिक्। कथयति दिशेः कर्मणि क्विन्। अत्रापि दिश धातुः यः वर्तते तस्मात् कर्मणि क्विन् प्रत्ययः निपात्यते, सर्वलोपः तस्य भवति। अतः दिक् मूलशब्दः दिश् इति भवति, तत्र तद् जष्ट्वकुत्वादीनि कार्याणि कृत्वा दिक् इति लभ्यते। दधृक् इत्यत्र किञ्चित् मम अधुना स्फुरति। दधृक् इत्यत्र दधृष इति आसीत् खलु, सः शान्तः वर्तते। अतः व्रश्च व्रश्च सृज मृज यज भ्राज छशांशः छशांशः, तेन यः आदेशः क्रियते सः तु मूर्धन्यः खलु। सत्यं सत्यं सत्यं, मूर्धन्यः क्रियते। नैव नैव, तस्य प्रवृत्तिः नास्ति तत्र, सः तु मूर्धन्यः एव। अस्तु, तर्हि अग्रे आयान्तु। दृशेः कर्मणि क्विन् नाम दिशधातुः भवति, तस्मात् कर्मणि क्विन् प्रत्ययः क्रियते। क्विनः तु सर्वलोपः भवति, दिश इत्येव अवशिष्यते। अतः तस्य प्रथमान्ततया अथवा पदे पदकार्यत्वेन, समासे पदकार्यत्वेन तत्र दिग् इत्येवं रीत्या श्रवणं जायमानम् अस्ति। दिगुष्णिगञ्चु दिग् इति। वस्तुतः निष्पन्नं रूपं तु दिश इत्यस्य दिक् इति भवति। दिक् अथवा दिग् इति रूपद्वयं भवति, एवं खलु? अग्रे तत्र कथयति सृजेः कर्मणि एतज्जातं, दिशेः अपि जानीमः। इदानीम् उष्णीक् इत्यस्मिन् विषये कथयति उत्पूर्वकात् नाम उद् इति उपसर्गः भवति, स्निहधातुः तत्र भवति। स्नेहेः क्विन् अर्थात् स्नेहधातोः तत्र क्विन् भवति। उदोदलोपः षत्वञ्च, अपि च उद् इत्यस्य यः दकारः वर्तते तस्य दकारस्य लोपः भवति षत्वञ्च, अपि च षत्वमपि तत्र भवति इति भावः। एवं खलु? अतः
प्रकृते इत्थम् अस्माभिः इदमिदं नाम उष्णिक् इत्यत्र इदं निपात्यते। तर्हि उद् स्निः इति भवति, तस्य दकारस्य लोपः भवति उद् स्नि। षत्वम् उद् ष्णि उष्णि नैव उदः दलोपः भवति खलु, उद् ष्णि स्नि इत्यस्य सकारस्य षत्वम् उष्णि। एवं खलु, हकारः तु तथैव अस्ति, उष्णिः इति भवति, तस्य उष्णिक् एवं रीत्या तत्र उष्णिग् एवं रीत्या तत्र मूले श्रवणं जायमानं वर्तते। वस्तुतः मूलतः अत्र शब्दः उष्णिः इति वर्तते। सम्यक् अग्रे कथयति। अञ्चेः सुपि उपपदे क्विन् नाम अञ्चु इत्यत्र किं निपात्यते? तर्हि अञ्च धातुः यः वर्तते उदित्, यस्य अञ्च इति अवशिष्यते, वस्तुतः मूलतः धातुः अञ्चु, तस्य उकारस्य इति संज्ञा भवति अञ्च। चकारान्तः अयं धातुः अस्माकं सविधे लभ्यते। एवं खलु, तत्रैव कथयति अञ्चेः सुप्युपपदे क्विन्। अग्रे कथयति युजेः केवलात् क्विन्। नैव, किम् उक्तं? युजेः इत्यस्य विषयः तु अग्रे गतः, ततः पूर्वम् अञ्चेः सुप्युपपदे क्विन् नाम अत्र यद्यपि मूले सुपि उपपदः नाम तस्य सुबन्तम् उपपदं किमपि न दृश्यमानं वर्तते, कस्य? अञ्च इति धातोः। तथापि अत्र उपपदे सत्यपि अञ्च धातोः क्विन् इति प्रत्ययः निपात्यते, तच्च उदाहरणेषु अग्रे स्फुटीभवेत् कदाचित्। इदानीं यः धातुः अत्र अस्माभिः चर्च्यमानः वर्तते तद्विषये कथयति युजेः केवलात् क्विन्। युज् धातुः यः वर्तते तस्मात् केवलात् क्विन् प्रत्ययः अत्र निपात्यते। अग्रे कथयति कृञ्चेः क्विन् नलोपाभावश्च निपात्यते। कृञ्च इति धातुः वर्तते, तस्मादपि तदेव कर्तरि क्विन्। एवं खलु, ततः तत्र कर्तरि वा अथवा यः कोऽपि तत्र कृदर्थः युक्तियुक्तः भवेत्, तस्मिन् अर्थे क्विन् प्रत्ययः निपात्यते। नलोपाभावश्च नाम नकारस्य लोपोऽपि न भवति, अतः कृञ्च इत्येव भवति। नाम अनितां हरोधाय लोपः इत्यनेन सूत्रेण नलोपः प्राप्यमाणः वर्तते, परन्तु निपातनवशात् अत्रापि नकारस्य लोपः न भवति इति भावः। अग्रे कथयति यद्यपि अञ्चेः केवलस्य एव उपादानं नाम अञ्च धातुः सूत्रे यः पठितः वर्तते दृश्यते, तस्य केवलस्य नाम एकस्य एव उपादानं नाम ग्रहणं कृतं वर्तते। पूर्वम् उक्तवान् खलु अञ्चेः सुप्युपपदे क्विन् इति। कथं सुप्युपपदे इत्युच्यते? तस्मात् पूर्वं किमपि अन्यत् सुबन्तम् उपपदं पठितं वर्तते वा? यथा ऋत्विग् इत्यत्र वर्तते, तथा तु अत्र न दृश्यते। अत्र तु अञ्च एतस्मात् पूर्वम् उष्णिक् इति दृश्यते, परन्तु तस्य तु भिन्नतया एव तत्तु भिन्नतया एव पृथक् पदं वर्तते। एवं खलु, अतः तां स्पष्टताम् अत्र कुर्वन्नस्ति। यद्यपि अञ्चेः केवलस्य एव उपादानं, तथापि उष्णिकशब्दसाहचर्यात् सोपपदस्य एव अञ्चेर्ग्रहणमित्याहुः। नाम उष्णिकशब्दः तत्र सोपपदः नाम तत्र उद् इति उपपदं भवति अथवा उपसर्गः भवति, उपसर्गाणाम् अपि उपपदत्वं भवितुमर्हति। तस्य साहचर्यवशात् प्रकृते अञ्च इत्यपि सोपपदम् एव गृह्यते इत्याहुः इति कथयन्ति। कथं? लक्ष्यानुरोधेन एव तदपि कथयन्ति। ततः तत्र एतावदुक्त्वा ततः कथयति निरुपपदादिति। मूले उक्तं निरुपपदात् युजेः क्विन्। नाम प्रकृते युज् धातुः यः जकारान्तत्वेन अस्माभिः प्रथमः शब्दः साधितः वर्तते, युज् स्वीकृतः यः वर्तते युज् इति, तस्मिन्
युज् इत्यत्रापि मूलतः यः धातुः भवति युजिर्योगे यस्य युज् इति अवशिष्यते तस्मात् क्विन् प्रत्ययः यः अत्र निपातितः वर्तते तस्य फलं तु तदेव कथयति व्याख्याता मूले तु उक्तवान् निरुपपदात् कुजे युजेः क्विन् नाम निरुपपदात् नाम निर् इति उपपदात् इति अर्थः न नाम उपपदरहितात् निर्गतम् उपपदं यस्मात् तद् निरुपपदं तादृशः यः तत्र युज् धातुः वर्तते तस्मात् क्विन् इति प्रत्ययः यः निपातितः वर्तते इति तु मूले उक्तं नाम निरुपपदात् युजेः क्विन् परन्तु किमर्थम् अग्रे तद् व्याख्याता कथयति क्विन् विधिफलं हि नुमो नस्य कुत्वमेव नुम् यः वर्तते तस्य नकारस्य कुत्वम् एव नुम् च असमासे एव वक्ष्यते समासे तु फलं किमस्ति फलम् एतावता ज्ञायते यत्र प्रथमः अर्धविरामः अस्यां पङ्क्तौ सम्पन्नः किं पश्यन्तु क्विन् विधिफलं हि नुमो नस्य कुत्वमेव नाम अत्र नुमागमः वक्ष्यते तस्य नकारस्य कुत्वं भवतु क्विन् प्रत्ययस्य कुः इति वक्ष्यते एवं खलु तत्र नुमागमार्थमपि युजेरसमासे इति वक्ष्यते ततः क्विन् प्रत्ययस्य कुः इति नेन तस्य नकारस्य कुत्वार्थं विधानमपि वक्ष्यते एवं खलु तत्र च नाम नुमः नस्य कुत्वं यद्वर्तते तदर्थं क्विन् प्रत्ययः अपेक्षितः वर्तते अतः अत्र क्विन् विधानं निपात्यते इति क्विन् विधानं यद् अत्र सर्वलोपि क्विन् यः अत्र चिन्त्यमानः वर्तते अथवा निपातनात् साध्यमानः वर्तते साध्यमानं यद् निपातनं वर्तते क्विनः तस्य फलं हि कथयति क्विन् विधिफलं हि नुमो नस्य कुत्वमेव नाम नुम् इत्यस्य यः नकारः वर्तते तस्य कुत्वं भवतु तदर्थमेव अग्रे नुम् च असमासे एव वक्ष्यते नुम् च यः वर्तते सः असमासे एव वक्ष्यते समासे तु अग्रे उक्तं समासे तु सुयुग् इत्यादौ जस्य चोः कुः इति कुत्वेन एव सिद्धतया क्विनि क्विपि च विशेषाभावात् इति भावः एषा पङ्क्तिः इतोपि स्पष्टा भवितुम् अर्हति यदा वयम् अग्रे तदेव युजेरसमासे क्विन् प्रत्ययस्य कुः युजेरसमासे इत्यस्मिन् सूत्रे च असमासे इति कुतः उक्तं तस्यापि विषयस्य यदा स्पष्टता अस्माकं पूर्णतया भविष्यति तदा यद्यपि अधुनापि यदि भवन्तः सामान्यतया युजेरसमासे अथवा क्विन् प्रत्ययस्य कुः इत्यस्य सूत्रार्थम् अवगत्य अथवा पूर्वं पठितवन्तः यदि स्युः तर्हि अधुनापि अनयोः द्वयोः पङ्क्त्योः नूनमेव तत्र स्पष्टीकरणं भवितुम् अर्हत्येव किमपि नास्ति नाम युज् इति सूत्रे निरुपपदात् युज् इत्यस्मात् नाम यस्य यत्किमपि उपपदं न भवति तादृशात् युज् प्रत्ययात् क्विन् इति निपात्यते इति यदुक्तं तस्य फलं किं प्रयोजनं किं तस्य प्रयोजनमस्ति क्विन् प्रत्ययस्य कुः इत्यस्य प्रवृत्तिः यच्च अस्माभिः अग्रे पठिष्यते अतः अत्र क्विनः निपातनं सूत्रेण कृतं वर्तते सूत्रे कृतं वर्तते यश्च क्विन् सूत्रान्तरेण वा अथवा लक्षणान्तरेण वा न सम्भवति तद् अत्र निपातनेन लभ्यते इति अयं विषयः अत्र यः उक्तः वर्तते सः अस्माभिः बुद्धौ स्थापनीयः अग्रे कथयति कनाविताविधिः मूले पश्यन्तु कनाविधौ अर्थात् क्विन् इत्येतस्मिन् प्रत्यये तत्र यः ककारः वर्तते यश्च नकारः वर्तते तयोः द्वयोः इति संज्ञा भवति कथं
केन सूत्रेण इति चेत् कथयति अग्रे लशक्वतद्धिते इति हलन्त्यम् इति च सूत्राभ्याम् इति शेषः। तत्र लशक्वतद्धिते इत्यनेन सूत्रेण हलन्त्यम् इत्यनेन च सूत्रेण एतत् कार्यद्वयं भवति इति भावः। कथयति वकारात् इकारस्तु उच्चारणार्थः। क्विन् इत्यत्र तत्र ककारस्य नकारस्य च इति संज्ञा यदि कृता तर्हि किम् अवशिष्टं वि इति खलु अवशिष्टं। वि यः वर्तते तत्र यः इकारः सः इकारः तु उच्चारणार्थकः एव किल, केवलः वर्तते वा न वा। अवशिष्टः कः व इति। ततः कथयति अथ क्विन्नन्तस्य कृतद्धित इति प्रातिपदिकत्वं वक्तुं क्विनः कृतसंज्ञां दर्शयति। एवं खलु। क्विन्नन्तः कः अस्ति युज्। यद्यपि क्विन् इत्यस्य यः वकारः एतावता अस्माकं सविधे लब्धः वर्तते तस्यापि लोपः करिष्यते। अग्रे अचिरेण सूत्रं पठिष्यते तेन लोपः करिष्यते, परन्तु ततः पूर्वं क्विन्नन्तं यद् वर्तते तस्य प्रातिपदिकसंज्ञा भवति। परन्तु प्रातिपदिकसंज्ञार्थं तत्र अर्थधातुरप्रत्ययः प्रातिपदिकमिति अपेक्षितं, तत्तु न सम्भवति, यतोहि युज् इति धातुः वर्तते। एवं खलु। प्रत्ययान्तस्यापि न भवति, यतोहि विन् इति प्रत्ययः वर्तते। तर्हि किं कर्तव्यं? तर्हि कृदन्तत्वात् प्रातिपदिकसंज्ञा वक्तव्या। कृदन्तत्वात् प्रातिपदिकसंज्ञा यदि वक्तव्या तर्हि अयं विन् कृतसंज्ञा कः भवेत् खलु। यथा णुल् त्रिच् इत्यादयः। यद्यपि सः विषयः पठितः अस्ति अस्माभिः, परन्तु ग्रन्थकारः अधुना आगत्य तद् वदन्नस्ति। अतः तत्र नाम प्रकृते क्विन् इत्यस्य कृतसंज्ञा वक्तव्या। तदर्थं कः नियमः, कथं ज्ञायते अयं कृत् वर्तते, तदर्थम् अग्रे अत्र सूत्रम् आरभ्यमाणं वर्तते। तदेव कथयति व्याख्याता। अथ क्विन्नन्तस्य कृतद्धित इति नाम कृतद्धितसमासाश्च इति प्रातिपदिकत्वं वक्तुं क्विनः कृतसंज्ञां दर्शयति। क्विन् यः वर्तते तस्य कृतसंज्ञां दर्शयति, प्रस्तौति अथवा कथयति। सूत्रं वर्तते भवद्भिः श्रुतचरं सूत्रं, प्रसिद्धं च सूत्रं कृदतिङ् इति। एवं खलु। सूत्रे द्वे पदे भवतः एकं पदं भवति कृद्, वस्तुतः कृत् इत्येव भवति। द्वितीयं पदं भवति अतिङ् इति। कृत् इति प्रथमाविभक्तेः एकवचनान्तं भवति। अतिङ् इति अपि प्रथमाविभक्तेः एकवचनान्तम् एव भवति। सम्यक्। न तिङ् अतिङ् न तत्पुरुषसमासः तत्र भवति। सम्यक्। तत्र कथयति व्याख्याता। वयं पश्यन्तः च स्मः तृतीयाध्यायस्य प्रथमपादस्य 93तमं सूत्रम् इदं भवति। तत्र कथयति धातोः इत्यधिकृतम्। अत्र समीपे एव धातोः इति सूत्रं भवति। धातोः तत्रोपपदं सप्तमी स्थं कृदतिङ् एवं रीत्या सूत्राणि भवन्ति। नाम इत्यधिकृतम् इति अधिकारः कृतः। प्रत्ययः इति च, प्रत्ययः परश्च इति खलु उच्यते, तस्मात् प्रत्ययः इत्यपि अत्र स्वीक्रियते। कथयति धातोः इति विहितविशेषणं। धातोः इति यद् वर्तते तद् विहितविशेषणं भवति। नाम धातोः विहितः यः प्रत्ययः एवम् अर्थः अत्र लभ्यते। तदेव कथयति धातोः विहितः प्रत्ययः इति अर्थः लभ्यते। इति अर्थः लभ्यते यदा वयं धातोः इति विहितविशेषणत्वं
स्वीकुर्मः कस्यचित् धातुशब्दस्वरूपस्य। कथयति धातोः इति अधिकृत्य विहितः इति यावत्, नाम धातोः इति अधिकारे विहितः, नाम धातोः इति अधिकारे सति परिगणितः यः धातुः तस्मात् धातोः विहितः इति अर्थः अत्र लभ्यते इति भावः। एवं खलु। ततः कथयति तदा इमाः सन्निहिते धात्वधिकारे इति। पश्यन्तु, मूले पश्यन्तु, सन्निहिते धात्वधिकारे। सन्निहिते नाम यत् समीपे एव वर्तते, सन्निहितः एव यः धातोरधिकारः वर्तते। तिङ्भिन्नः प्रत्ययः कृतसंज्ञः स्यात्। नाम धातोः, नाम सन्निहितः यः धातोः अधिकारः अत्र वर्तते, अस्य सूत्रस्य समीपस्थः धातोः इति यः अधिकारः वर्तते, एवं खलु, तस्मिन् अधिकारे तिङ्भिन्नः यः प्रत्ययः भवति, नाम तादृशः प्रत्ययः यः तिङ् न भवति, यतोहि धातोः अधिकारे तिङ् अपि विहितः वर्तते। अयञ्च अर्थः कुतः लभ्यते? अतिङ् इत्येतस्मात् लभ्यते। सम्यक्। तर्हि तिङ् भिन्नः यः प्रत्ययः वर्तते, तिङ्कः तिप्तस्थि इत्यतः आरभ्य इट् वहि महिङ् इति महिङ् इत्यस्य इत्यस्य ङकारेण सह, महिङ् इति प्रत्ययस्य ङकारेण एकः प्रत्याहारः निर्मीयते, एवं खलु। अतः तत्र नाम अष्टादशप्रत्ययाः आहत्य लभ्यन्ते। नवप्रत्ययाः तिप्तस्थि इत्यादयः, नव च प्रत्ययाः त आताञ्झ इत्यादयः। एतान् विहाय एते कृतसंज्ञकाः न सन्ति। एतान् विहाय अन्ये ये सन्ति तेषां कृतसंज्ञा भवत्येव इति। सम्यक्। तदेव कथयति सन्निहिते धात्वधिकारे इति। ततः अग्रे उक्तम्, आदौ सूत्रार्थः ज्ञातः खलु। सन्निहिते धात्वधिकारे तिङ्भिन्नः प्रत्ययः कृतसंज्ञः स्यात्। तस्मिन्नेव अयं विन् अपि भवति, यः च तिङ् नास्ति। अग्रे कथयति सन्निहिते धातोः अधिकारे इति कुतः उक्तम्? कथयति तेन णिजादिनिरासः। एवं खलु। तत्र अन्येपि प्रत्ययाः भवन्ति ये धातुभ्यः विधीयन्ते, के णिजादयः। एवं खलु। तेषां निरासः अत्र विधीयते, नाम ते सन्निहिताः न सन्ति इति कृत्वा। एवं किल। इदानीं यदि अत्र चुरादिस्थः णिचयः वर्तते, तं यदि पश्यामः, सत्यं सत्यापपाशरूपवीणातूलश्लोकसेनारोमत्वचवर्मवर्णचूर्णचुरादिभ्यो णिच् इति। एवं खलु। तत्तु क्व वर्तते? तत्तु तृतीयाध्यायस्य प्रथमपादस्य 25तमं सूत्रं भवति। एवं किल। सत्यापपाश इत्यादि सूत्रं तृतीयाध्यायस्य प्रथमपादस्य 25तमं सूत्रं भवति। तत्रापि धातोः इत्यस्य एकः अधिकारः वर्तते। कुतः? धातोरेकाचो हलादेः क्रियासमविहारे यङ्, तत्रापि एकः धातोः अधिकारः वर्तते। इदञ्च यत् सूत्रं वर्तते द्वितीयं, किं? धातोः इति, तत्तु अग्रे आगत्य वर्तते।
तृतीयाध्यायस्य प्रथमपादस्य 91तमं सूत्रं तद् भवति। 92तमं तत्रोपपदं सप्तमीस्थं, 93तमं कृदतिङ् इति भवति। तर्हि सन्निहितः धातोः अधिकारः कः? अत्रैव इतः पूर्वमेकं सूत्रं वर्तते, ततः पूर्वमेकं सूत्रं वर्तते धातोः इति। तर्हि इदं तु 91तमं सूत्रं वर्तते। तत्र तु धातुरेकाचो हलादेः समव्यवहारेण इति तत्र धातोः इति यत् पठितं तस्य धातोः समीपे एव णिचपि पठितः सत्यापपाशरूपमेण। एवं खलु चुरादिगणे पठितेभ्यः धातुभ्यः येन णिच् विधीयते, तत्रापि एकः णिच् विहितः। एवं खलु। अतः प्रकृते एतादृश अर्थस्वीकारेण किं सन्निहिते धात्वधिकारे, एवं खलु, तत्र धातोः विहितः यः णिज् तस्य निरासो भवति, नाम तस्य निवारणं भवति, तद् न स्वीक्रियते, तस्य कृतसंज्ञा न भवति। एवं खलु। अतः सन्निहित नाम कृदतिङ् इत्यस्य सूत्रस्य सन्निहितः यः धातोः अधिकारः वर्तते तस्मादेव विहितः यः तिङ् भिन्नः प्रत्ययः तस्य कृतसंज्ञा भवति इत्युच्यते। अयं विषयः सम्यक्तया अत्रैव बुद्धौ अस्माभिः स्थापनीयः। कुतः? यतोहि अत्र तु प्रसङ्गवशात् कृतः केषां कृतसंज्ञा भवति इति उच्यते, परन्तु अग्रिमेषु प्रकरणेषु तावत् कृतसंज्ञा येषां प्रत्ययानां वर्तते इत्येतस्य विषये महती अपेक्षा अस्माकं भविष्यति। तत्र कृतां चर्चा नूनं भविष्यति। तादृशं प्रकरणं प्रायः न स्यात् किमपि यत्र कृतां चर्चा न स्यात्। अतः अष्टाध्याय्यां कृतसंज्ञकाः प्रत्ययाः क्व इति स्पष्टता अत्रैव दृढतया शाश्वततया बुद्धौ अस्माभिः स्थापनीया। सम्यक्। एवञ्च वयं पश्यन्तः स्मः ऋत्विक्दध्रिक् इति सूत्रं तृतीयाध्यायस्य द्वितीयपादस्य 59तमं सूत्रं वर्तते। अतः प्रकृते तत्र नाम विन् प्रत्ययान्तः यः युज् शब्दः निपातितः तस्य विन् इत्यस्य कृतसंज्ञा सिद्ध्यति। निपातनवशाद् वा तत्र विन् अस्ति, परन्तु अस्ति तु कृदधिकारे एव किल। अतः तस्यापि सोऽपि कृतप्रत्ययः कृतसंज्ञकः अधुना सम्पन्नः। कथयति युज् व इति स्थिते विन् इत्यस्य व इति खलु विशिष्टमासीत्। व इति कृतसंज्ञकः वर्तते इति ज्ञातम्। अतः कृत्तद्धितसमासाश्च इत्यनेन युज् इत्यस्य प्रातिपदिकसंज्ञा भवति। धातुः इदानीं प्रातिपदिकत्वेन अस्माकं सविधे उपलब्धो भवति। समीचीनम्। अग्रे कथयति युज् व इति स्थिते सूत्रमारभ्यते। यतोहि अस्य व इत्यस्य लोपः कर्तव्यः वेरप्रक्तस्य इति वयम् असकृतश्रुतवन्तः एतावत् पर्यन्तम्। व्याख्यात्र अस्माकं कृते सूचितं तस्य विषये, परन्तु सूत्रं तु अधुना पठ्यमानं वर्तते। अतः सूत्रमस्ति वेरप्रक्तस्य इति। सूत्रे द्वे पदे स्तः। वेः इत्येकम्, अपृक्तस्य इति चापरम्। एवं खलु। तत्र वेः इति षष्ठ्यन्तं पदं भवति वि इत्यस्य। अपृक्तस्य इति षष्ठीविभक्तेः एकवचनं भवति इत्यपि। व्याख्याता कथयति, वयं पश्यन्तः स्मः षष्ठमिदं सूत्रं वर्तते, तत्रापि प्रथमे पादे वर्तते। व्याख्याता कथयति लोपो विवरवलि इत्यतः लोपः इत्यनुवर्तते। समीचीनं। कथयति उत्सृष्टानुबन्धाः सर्वे
अस्तु अस्तु आदौ सूत्रार्थं पश्यामः। मूले पश्यन्तु। नैव सूत्रार्थमपि अग्रे एव वक्ष्यति, नाम सूत्रार्थं प्रति अपि अग्रे एव इङ्गितं करिष्यति। भवतु नाम तर्हि यथा व्याख्याता नयन् अस्ति तथैव गच्छामः। कथयति उत्सृष्टानुबन्धाः सर्वे विवादयः वेः इत्यनेन गृह्यन्ते। उत्सृष्टम् अर्थात् सामान्यं, सामान्यतया ये अनुबन्धाः अन्यत्रापि अस्य वेः साकं दृश्यन्ते, सः सर्वविधोऽपि विः अत्र ग्राह्यः। क्वचित् विन् मध्ये श्रूयते, यथा अत्र श्रूयमाणः वर्तते। क्वचिदयं वि क्विप् इति प्रत्ययस्य मध्ये श्रूयते, यथा अत्रापि श्रूयमाणः वर्तते। क्वचित् अयं वि विच् इत्यस्मिन् प्रत्यये श्रूयते, यथा अत्रापि श्रूयमाणः वर्तते। अतः क्विप् वा भवतु, विच् वा भवतु, विन् वा भवतु, अत्र सर्वत्रापि यः वि वर्तते, ये तत्र क्विवादयः ये केऽपि वर्तन्ते, के उत्सृष्टानुबन्धाः, उत्सृष्टाः अनुबन्धाः येषाम्, अतः उत्सृष्टाः अनुबन्धाः येषां ते उत्सृष्टानुबन्धाः के क्विबादयः। नाम अन्ये उत्सृष्टाः नाम सामान्यतया अन्ये भिन्नाः अपि अनुबन्धाः यदि दृश्यमानाः सन्ति एतेन वि इत्यनेन सः सर्वविधोऽपि विः अत्र ग्राह्यः इति भावः। अत एव भवन्तः दृष्टवन्तः स्युः बहुत्र पूर्वं यत्र क्विप् इति भवति तस्यापि वि एतस्मात् लब्धः यः वकारः वर्तते तस्य वयं वेरप्रयुक्तस्य इत्यनेन लोपम् उक्तवन्तः। सम्यक्। कथयति इकारः उच्चारणार्थः, नाम वि इत्यत्र इकारः उच्चारणार्थः वर्तते। एवमेव क्विप् विच् इत्यादिषु अपि। कुतः कथयति अप्रक्तग्रहणात् इति। वेरप्रयुक्तस्य विः कदापि यदि वि इति उच्चार्यमाणं वर्तते तर्हि सः कदापि अपृक्तः भवितुमर्हति वा? न सुतरां। कुतः? अपृक्त एकाल् प्रत्ययः इति अस्माभिः पूर्वं पठितं वर्तते। यदि यः एकाल् प्रत्ययः भवति, एक एव अल् यत्र भवति तस्यैव अपृक्त इति नाम भवति। यदि अत्र इकारोऽपि स्यात् तर्हि तु अस्य अपृक्तत्वमेव नास्ति। अतः एतेन ज्ञायते यद् अत्र क्विपि वा विचि वा विनि वा इत्यत्र सर्वत्रापि इकारः उच्चारणार्थकः एव इति। तदाह अपृक्तस्य वस्य इति मूले पश्यन्तु। अपृक्तस्य वस्य लोपः स्यात् इति। अपृक्तसंज्ञकः यः व इति लब्धः वर्तते वि इत्यस्य, तत्र यद्यपि उच्चारणार्थकः इकारः, तत्र तादृशस्य लोपः भवति इति। तर्हि युज् व इत्यत्र खलु स्मः, वकारस्य लोपः भवति। अस्तु, तद्विषये तु चर्चा करिष्यत एव, परन्तु ततः पूर्वं कथयति, प्रत्युदाहरणमेकं कथयति व्याख्याता। कथयति अपृक्तस्य इति किं जागृविः इति। एवं खलु अत्र औणादिकः क्विन् प्रत्ययः भवति जागृविः इत्यत्र। परन्तु विशेषः एषः, अत्र यः इकारः वर्तते सः उच्चारणार्थकः नास्ति, सः वस्तुतः तत्र अस्ति। जागृविः इति शब्दः वेदस्य क्षन्तव्यः वेदादिषु अथवा वैदिकग्रन्थेषु अग्नेः अर्थे उपयुज्यते। जागृविः इकारान्तः शब्दः अस्ति एषः। अत्र जागृ इति धातुः यः भवति ऋकारान्तः, जागृ इति धातुः ऋकारान्तः वर्तते, अजन्तः, न तु ऋदित् अर्थात् गकारान्तः नास्ति। कथयति
जागृविः इत्यत्र जागृ इति यः वर्तते धातुः, तस्मात् क्विन् इति औणादिकः प्रत्ययः भवति। चतुर्थपादस्य पञ्चपञ्चाशं सूत्रं भवति उणादिषु, वयमग्रे द्रक्ष्यामः। तत्र ककारस्य इति संज्ञा भवति, नकारस्य अपि इति संज्ञा भवति, इकारस्य तु न भवति। एवं खलु? तर्हि यदि अस्मिन् सूत्रे अपृक्तस्य इति ग्रहणं न क्रियेत, तदेव खलु पृच्छमानं वर्तते, अपृक्तस्य इति किं वा न वा? अपृक्तस्य इत्यस्य ग्रहणं यद्यत्र न क्रियेत, तर्हि तत्र इकारसहितस्य व अर्थात् वि इत्यस्य अपि लोपः स्यात्। तस्मात् जागृविः इति रूपं नापेक्षितं इति न लभ्येत, जागृ इत्येकमेव रूपं स्यात्, यत्तु अनिष्टं वर्तते। रूपं तु जागृविः इति अपेक्षितम् अग्नेः अर्थे, अग्निः इत्यर्थः। अतः अनपृक्तस्य वि इत्यस्यापि लोपः यथा न स्यात्, तदर्थं तत्र वेः अपृक्तस्य इति सूत्रे अपृक्तस्य इत्यस्य पदस्य ग्रहणं कृतम् इति भावः। समीचीनम्। ततः अग्रे उच्यते क्विनः कृतसंज्ञायाः प्रयोजनमाह। भोः, कृदतिङ् इत्यनेन नाम तस्मिन् अधिकारे ऋत्विक्दत्तिक् इत्यपि सूत्रं भवति। अस्मिन् च सूत्रे युज् इति क्विन् प्रत्ययान्तं निपातितमिति भवद्भिः उक्तं विस्तरेण व्याख्यानेन। तस्य विन् इति यः वर्तते, तस्य विनः अयं किं कथयनस्ति, क्विनः इति कथयनस्ति। क्विन् नास्ति खलु, युज् धातोः विन् इति निपातितः इत्युक्तं खलु। मूले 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 एव उक्तं खलु। न न न, क्विन् एव क्विन् एव क्विन् एव। निरुपपदाद् युजेः क्विन्। सत्यं सत्यं सत्यं। सम्यगेव सम्यगेव सम्यगेव। क्विनः विन् अवशिष्यते इति तावदेव। अस्तु, नकारस्यापि इति संज्ञा भवति, इकारः नाम अत्र तु किमपि नावशिष्यते इति भावः। वेरपृक्तस्य इत्यनेन सर्वं लुप्तं भवति। आम्, जागृविः इत्यत्र तु भिन्ना कथा, तत्तु उक्तमेव। तत्र तु इकारः उच्चारणार्थकः नास्ति, अतः सः अपृक्तः नास्ति, अतः वकारस्य लोपोऽपि न भवति। अस्तु, ततः प्रकृते किं किम् उच्यते, क्विनः कृतसंज्ञायाः प्रयोजनमाह। नाम क्विन् इति यः वर्तते तस्य कृतसंज्ञा कुतः उच्यते, तत्र प्रयोजनं किम्? अतः तस्य कृतसंज्ञायां तत्र प्रयोजनम् उक्तं वर्तते। प्रयोजनमाह किमाह, कृत्तद्धिते इति मूले स्मारयन् अस्ति। कृत्तद्धित इति प्रातिपदिकात् स्वादयः, कृत्तद्धितसमासाश्च इति पूर्वं पठितमेव अस्ति अस्माभिः। तत्र प्रत्ययान्तत्वात् प्रातिपदिकसंज्ञा न प्राप्ता भवति अर्थवत् सूत्रेण इति कृत्वा एतेन सूत्रेण तत्र कृदन्तत्वात् नाम कृतप्रत्ययान्तत्वात् प्रातिपदिकत्वम् उच्यते। कृतप्रत्ययान्तत्वादपि प्रातिपदिकत्वम् उच्यते। तद्धितान्तानामपि प्रातिपदिकसंज्ञा भवत्येव। एवं खलु? अतः युज् इति प्रातिपदिकम् अधुना अस्माकं सविधे उपलब्धं वर्तते। एवं किल? तर्हि तत्र क्विनः अग्रे किं कथयति? आं, तर्हि किं प्रातिपदिकत्वं सिद्धम् एतावता, परन्तु एतावता अपेक्षितं यद्रूपं तत्तु न सिद्धं खलु। अपेक्षितं किमस्ति, लक्ष्यं किमस्ति? युङ्। लक्ष्यमस्ति युङ्। अतः तस्य साधनाय इतोपि अत्र कानिचन विधानानि अस्माभिः वर्तन्ते पठनीयानि जागरूकतया। अस्तु, तदर्थं सूत्रमग्रे वर्तते। वयं कस्यां स्थितौ स्मः अधुना? युज् तावदेव।
अत्र विभक्ति नाम स्वादयः विहितः वर्तते, नाम सुप्रत्ययः परतः विहितः वर्तते। प्रथमाविभक्तेः एकवचनस्य च अयं प्रसङ्गः। सम्यक्। तत्र सूत्रमस्ति अग्रे, युजे रसमासे इत्यस्ति। सूत्रे द्वे पदे स्तः। युजेः इत्येकं पदं भवति, षष्ठ्यन्तमिदं पदं भवति, षष्ठीविभक्तेः एकवचनान्तम्। इकानिर्देशः अत्र कृतः वर्तते इति चिन्तयामि। विशेषः यदि कोऽपि स्यात् द्रक्ष्यामः। असमासे सप्तम्यन्तं पदं भवति, सप्तमीविभक्तेः एकवचनं भवति, स्पष्टं ज्ञायते दृष्ट्वा। तत्र न समासः असमासः, तस्मिन् असमासे एवं रीत्या विग्रहः क्रियते। एवं खलु? तत्र व्याख्याता कथयति, उगिदचाम् इत्यतः सर्वनामस्थाने इत्यनुवर्तते। उगिदचां सर्वनामस्थाने धातोः इत्यस्मात् सूत्रात् सर्वनामस्थाने इत्यस्य अनुवर्तनं भवति। अपि च किम् अनुवर्तते? कथयति, इदितोनुं धातोः इत्यतः नुमिति च। इदितोनुं धातोः इत्यस्मात् नुम् इत्यस्य च अनुवर्तनं भवति। सम्यक्। तदाह नुं स्यादित्यादिना मूलसूत्रार्थः द्रष्टव्यः। किमुक्तं, कथमुक्तं? युजेः सर्वनामस्थाने नुं स्यात् असमासे इति। नाम युज् धातुः यः वर्तते तस्मात्, अथवा युज् धातोः सकाशात् अधुना अस्माकं सविधे लब्धं वर्तते प्रातिपदिकं, मूलतः तु तत्र धातुरेव खलु, अतः नाम तस्मात् सर्वनामस्थानसंज्ञकः प्रत्ययः यदा परतः भवति तदा तस्य युज् इत्यस्य नुम् इति आगमः भवति। परन्तु कदा? यदा सः नुम् असमासावस्थापन्नः भवति, असमासावस्थायां भवति तदैव, न तु समासे। तत्र समासेऽपि विशेषः पठनीयः वर्तते, तद् अग्रे ज्ञास्यते। एवं किल? अग्रे उच्यते, सुलोपः संयोगान्तलोपः, अर्थात् तदेव अग्रे कथयन्नस्ति। युज् युनज् इति स्थिते, नाम युज् इत्यस्य नुमुक्तः नुम् अस्ति, मित् तस्य न अवशिष्यते, उकारः उच्चारणार्थः, अतः मिदचोन्त्यात् इति परिभाषाबलात् युज् इत्यत्र यकारोत्तरवर्ती यः उकारः, तस्मात् परतः आगत्य अयं नुम् तिष्ठति। अतः का स्थितिः? व्याख्यात्र स्थितिः उच्यमाना वर्तते। युनज् इति स्थिते कथयति, युनज् इति स्थिते प्रक्रियां दर्शयति। सुलोप इति सुप्रत्ययोऽपि विहितः वर्तते खलु। युनजसु मूले वदनस्ति, सुलोपः नाम सोर्लोपः भवति। एवं खलु? का स्थितिः जायते? युनज् इति स्थितिः जायते। अग्रे कथयति, परत्वात् पूर्वं नुमि ततः हल्ङ्यादिलोप इति भावः। हल्ङ्यादिना सोर्लोपः भवति इति। अग्रे कथयति, इङ्गितं करोति मूलं प्रति संयोगान्तलोप इति। मूले उक्तं खलु, संयोगान्तलोपः नाम युनज् इत्यवस्थायां, नाम यदा सोर्लोपः विहितः ततः परं संयोगान्तस्य लोपः इत्यनेन जकारस्यापि लोपः भवति। वानव, जकारस्यापि लोपः यदा भवति तर्हि किम् अवशिष्यते? युन् इति अवशिष्यते। एवं खलु? इदानीं युन् इति एतावता अस्माकं सविधे आगतं वर्तते। तर्हि अग्रे किं कार्यं कर्तव्यं येन निष्पन्नं रूपं युङ् इति, नाम कवर्गपञ्चमः अन्ते श्रूयते खलु, युङ् इति लभ्येत। तदर्थं तत् कार्यम् अग्रिमसूत्रेण अस्माकं कृते बोधयिष्यते। तच्च सूत्रम् अस्माभिः तत्र अग्रिमे पाठे एव पठिष्यते। वयम् अद्यतनपाठं तावत् अत्रैव उपसंहरामः। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्य अस्य अस्माकं क्रमे तत्र चतुस्त्रिंशः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।